मुक्ति मुद्रा सतसुकृत नाम अविगत कबीर सतगुरुम शशिवरम परशरम केशरम वरधरम चतुर्भुजम नराकारम निर्मलम निर्विषम निरालंबम वासुदेवम विशंबरम अनादि आदम पारब्रह्म प्रथिन्नम चिदानंदम चिदगणम चिंतामणि अलफ रूपम अलिल ध्वजम अवर्णवर्णम अजूनिजंदम अजात जातम अजर अमरम अधरधारम वज्र पिंजरम तेजधारम चंद्र साजम सलील गैलम अक्षर वृक्षम समाधानम ऊर्ध्वमूलम अधशाखम त्रिशूल मालम अगर खोलम अर्श पुष्पम ध्यान धूपम निरालंबम नरेशानम अजीत जीतम अटल गुमटम शंख कलशम कलारूपम सिंध साधम अचिन चीनम अलल ध्यानम अनिन रूपम ऊर्ध्वरेखा अजनम जामम शंख स्वर्ग श्रेष्ठम कुंड कल्पम ओम आकाश बोधम विद्यानंदम विधि कर्मम कूरंब साजम सकल भूतम कच्छ मच्छ बारह वर्णम चंद सूरज पौन पानी धौल धरणम जर्जरीभूतम सकल सेना निर्वेकम नरसिंह साकारम कलारूपम बलिभावनम ग्रहागजनम अदग ध्यावनम रंगरापति रंकारम शेष रूपम अखंड मंडलम सेंस शाखा अविचलम परशुराम रामचंद्रम भरत चित्रम लक्ष्मणम घटाघोरम शबदनादम असुर चूर्णम मर्दनम हिरणाकुश रावण बाली बीनम सहस्रा बाहु शंखासुरम वत्सासुर से दमन कीने कंस केसी मर्दनम शंख चक्रम गदा पद्मम मोर मुकुटम भृगुलातम बाल तिलकम कलमली चारुण चूर्णम शिशुपाल बालम वदन विष्णु कृष्णम राम रूप धारणम कबीर ही है गुप्त लीला करणम किली किली किलियम भद्रभूरम शंख दाने दमन दूतम पलकनासम विलंबनम कालभद्रम गोरकुंडम धर्मराय धारणम शंख दूतम सालकर्मम भक्ति भाव वारणम आदि मूलम शंख पुष्पम ब्रह्म विष्णु शिव साजतम अचराचरम देवदूतम लोकपालम गरुड़गामी अनंत वर्णम वर्धन बालम नागनाथी गिरागामी अष्टभुजी विशालतम विराट माली कबीर रामम हिरंबर हीर मनोहरम मुकंद माधव विलंबनम विलास रूपम गुष्टनादम सूक्ष्म वेदम रंग यजुषाम अथर्वम से भिन्न सूक्ष्म वेद उच्चारणम चार खानी चार वाणी ब्रह्मनादम उच्चरम कपिल मुनियम हिरण हेरम अराहिरम विशुम्बरम शिव शक्ति रूपम कैलाशवासी कलंद्रम सावित्री लक्ष्मी गौरी देवी गणेश पूजा विलंबनम नवग्रह साल सलील संख्या करम भरम भंजनम लोक लोका पर्वतम पृथ्वीला प्रदीषणम पलकपारम निराधारम सेवनाद्रि गंजनम ब्रह्मनाद कपोलडोलम सर्वमय समूलम ध्यानम अमोघ सहस्त्र उर्वसम धर्म धीरम कमलनाभम कोटि यग युगा युगम मूल कमलम स्वाद चक्रम रवनपुरम रिंचकम उर्कालम ऊर्धमूलम कंठ कमलम संसतम तिरकुटी तिरमाल तीरम सहस कमलम परसतम परानंदनी कामधेनम सेवनम कल्पवृक्षतम अगम पंथ अमान ध्यानम सुरति नृत्य समाधियम पांच इंद्रिय मन विस्मरम नेस बगलम बाद्यम शंख कल्प युग युगादम महापरलो स्थिरम ब्रह्मंड इंद्रवज्रम शिव त्रिशूलम विष्णु चक्र सुदर्शनम पिंड प्राणम रोम रोमम शीश चरणम साजतम क्षीर समुद्र शेष स्याई सह शाखा सीरतम पराज्ञानम प्राधानम परम पदम परसत अष्ट सिद्धि नो निधि नादम मुक्ति मोक्ष लबंतम अगम दीप असंख्य कमलम तेज पुंज जलकंतम अटल पुरुष कबीर अनादिम बाणी विलोकम पुलकतम अचल धाम समूल समर्थ आदि अंत अगोचरम शंख तूर जहूर ज्योति अलल आसन जगमगम शंख झालर नाद बाणी भेरी तुरही बाजही मुरली मगन महबूब खूबम हाजिर हजूर निवाजही स्वर्ग सालम पदम पानम अनभूते भूत वसंतानम धर्मशाला सूचे साचम ध्यान धूप नरेशानम अगम गमनम अजनम अजामम सहस शाखा सेवनम गोष्ठ मधुरम कल्परूपम मूले मूल मुकंदानम पाताले से चरण कमलम मध्य नाभि निरालबम गगन सुन शीस मुकुटम शंख भुजा विषमराजम श्वेत छत्रम धनम धीरम मुकुटमणि बैरागरम ऐसा पुरुष कबीरम शंख कल्पम युगा युगम। अमर पद सुख सागरम कोटि भानम आनंद रूपम कनकधार कलंद्रम शंख पुष्पम अक्षय वृक्षमम समाधानम अजाहरम सकल सुन शैल शैलम अनुभूतम भीतर बाहरम प्रथम चरणम मंत्रम सत्सुकृत अभिगत कबीर ओम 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 किलियम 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 हरियम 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 श्रियम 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 सोहम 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 सत्यम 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 सत्यम। जो अभयपद गायत्री पटल पढ़न्ते अर्थ धर्म काम मोक्ष पूर्ण फल बनते। यो मंत्र वाचम काछम साचम कह गरीबम सतगुर भेद विचारम।